ओम विश्वानि देव सवितर्तुर्यानि परासुगा यत्पत्रं तन्न आसुगा मुनित्रयं नमस्कृत्य भक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तदेकवारं वयं स्मरामः। वयं द्वन्द्वसमासप्रकरणे भवामः। अस्मिन् द्वन्द्वसमासप्रकरणे गतपाठः यः प्रवृत्तः सः नवमः पाठः। तस्मिन् नवमे पाठे अस्माभिः विशिष्टलिङ्गो नदीदेशो ग्रामाः इति सूत्रस्थः विचारः कृतः। अवशिष्टः विचारः देशवाचिनां शब्दानां तत्र अग्रामाणां च ग्रामभिन्नानां विशिष्टलिङ्गानां च उदाहरणं दृष्टं। कुरवश्च कुरुक्षेत्रं च कुरुक्षेत्रम् इति। ततः तत्र आगतानि प्रत्युदाहरणानि दृष्टानि। प्रत्युदाहरणेषु तत्र गंगा यमुने मद्रकेकयाः इति प्रत्युदाहरणद्वयं दृष्टम्। अनयोः साम्यलिङ्गत्वं भवति इति कृत्वा तत्र एकशेषः न भवति। विपरीतलिङ्गानां विशिष्टलिङ्गानाम् एव एकशेषः भवति इति वयं जानीमः। भवतु। ततः परम् अग्रामाः किं जाम्बवं नगरं शालूकीनी ग्रामः इत्यनयोः नाम जाम्बवं शालूकिनी इत्यनयोः तत्र इतरेतरयोगः एव भवति। कुतः शालूकिनी इति शब्दः देशवाची सन् ग्रामवाचकः अपि वर्तते इति कृत्वा अतः जाम्बवशालूकिन्यौ इत्येव तत्र प्रयुज्यते। ततः परम् अस्माभिः सूत्रं पठितं। क्षुद्रजन्तवः क्षुद्रप्राणिनः ये सन्ति तेषां क्षुद्रप्राणिवाचकानां शब्दानां समाहारे एव द्वन्द्वे एकवत् भावः भवति। यूकालिक्षम् अपि च तत्र के क्षुद्रजन्तवः भवन्ति इति चेत् भाष्यस्य तत्र पङ्क्तिं लिखितवान् एषः आनकुलात् क्षुद्रजन्तवः। तत्र नकुलात् पूर्वम् अपि च तत्र कनिष्ठाः नाम नकुलात् पूर्वं ये केऽपि तत्र प्राणिनः सन्ति ते क्षुद्रजन्तुषु अन्तर्भवन्ति इति। ततः परम् अस्माभिः सूत्रं पठितं येषाञ्च विरोधः शाश्वतिकः इति। येषां शाश्वतिकः विरोधः भवति तेषामपि मिथः समाहारे वाच्ये द्वन्द्वे एकवद्भावः भवति। अहिनकुलम् इति तत्र उदाहरणं दृष्टम्। ततः इदानीम् अग्रे कश्चन विचारः अस्माभिः आरब्धः वर्तते। नैव विचारः समाप्तः एव। गोव्याघ्रं काकोलुकम् कः विचारः कृतः आसीत् इत्यादौ नाम गोव्याघ्रं काकोलुकम् इति इत्यादौ इति प्रयोगेषु तत्र कथयति परत्वात् विभाषा वृक्षमृगतृणधान्य इति प्राप्तं। परन्तु प्रकृतसूत्रे येषाञ्च विरोधः शाश्वतिकः इत्यस्मिन् सूत्रे तत्र चकारपाठसामर्थ्यात् बाधितं भवति, तस्य बाधः भवति इत्यर्थः। एवं किल? एवं तर्हि अग्रिमं सूत्रम् अस्माभिः इदानीं पठनीयं वर्तते। एतावान् विषयः अस्माभिः गते पाठे विचारितः। दशमः पाठः इदानीम् अस्माकम् आरभ्यते द्वन्द्वसमासस्य। एकघण्टात्मकः पाठः अस्माकं सर्वोऽपि भवति इति वयं जानीमः एव। अस्तु, सूत्रमस्ति शूद्राणामनिरवसितानाम् इति। पदच्छेदः शूद्राणाम् इति षष्ठीविभक्तेः बहुवचनम् अस्ति। अनिरवसितानाम् इति
अपि षष्ठीविभक्तेः बहुवचनं वर्तते। मिथः विशेष्य विशेषणभावः अनयोः पदयोः वर्तते। अनयोः पदयोः नाम शूद्राणाम् इति विशेष्यपदं वर्तते, तस्य अनिरवसितानाम् इति विशेषणपदं वर्तते। अनिरवसितानाम् इति। अनिरवसितानाम् इत्यस्य पदस्य च्छेदः कथम् इति चेत् न निरवसिताः अनिरवसिताः इति। तेषाम् अनिरवसितानाम् इति। द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यतः द्वन्द्वः इत्यनुवर्तते एकवचनम्, द्विगुरेकवचनम् इत्यतः एकवचनम् इत्यनुवर्तते। निरवसिताः नाम निष्कासिताः, बहिष्कृताः इत्यर्थः। अनिरवसितः अबहिष्कृताः इति। अस्तु, व्याख्याता कथं प्रवेशयन्नस्ति सूत्रार्थप्रपञ्चम् इति पश्यामः। कथयति अनिरवसितशब्दं व्याचष्टे, नाम अनिरवसितशब्दः यः अस्ति तस्य अर्थं कथयति। कमर्थं कथयति इति चेत् अबहिष्कृतानाम् इति कथयति। तत्र अग्रे कथयति, नाम येषां बहिष्कारः न कृतः, ये न बहिष्कृताः वर्तन्ते ते अत्र गृह्यन्ते। कथयति, अग्रे कथयति, यैः भुक्तं पात्रं क्षारोदक प्रक्षालनेन संस्करणेनापि न शुध्यति ते निरवसिताः चाण्डालादयः। एवं खलु, नाम तथा ते दुष्टं पदार्थं खादन्ति यस्मिन् पात्रे, यस्य पदार्थस्य अस्माभिः कल्पनापि न कर्तुं शक्नुमः, तादृशं पदार्थं ते आहारत्वेन खादन्ति केचन शूद्राः। नाम अतीव दुष्टं मांसम् अथवा मांसादपि ऊर्ध्वम् अनिष्टः पदार्थः यैः भुज्यते तदेव अत्र उच्यमानः वर्तते। यैः भुक्तं पात्रं क्षारोदक प्रक्षालनेन संस्कारेणापि न शुध्यते, नाम क्षारोदक, क्षारद्वारा, क्षार नाम पदार्थविशेषः येन पात्राणि मार्ज्यन्ते। क्षारोदक प्रक्षालनेन, उदक नाम जलम्, तेन प्रक्षालनेन संस्कारेणापि, सम्यक्तया संस्कार प्रक्षालन संस्कारेणापि, प्रक्षालनाख्येन संस्कारेणापि न शुध्यति। यैः यस्मिन् पात्रे भुक्तं तद् खादनानन्तरं तेषां पात्रस्य सम्यक् मार्जनं क्रियते चेदपि न शुध्यति यत् पात्रं, तथापि तस्मात् पात्रात् दुर्गन्धः आगच्छति, तथा दुष्टः पदार्थः तैः क्लिष्टमांसादिपरः भुक्तः भवति तस्मिन् पात्रे। ते निरवसिताः चाण्डालादयः। अथ पूर्वं कदाचित् व्यवस्था तादृशी स्यात्, ये तादृशाः चाण्डालादयः धूर्ताः, नाम तावत् अधर्ममार्गे सरन्तः तथा दुष्टं पदार्थं वेदविरुद्धम् आहारपद्धतिविरुद्धं खादन्ति पात्रे, यत् तेषां भुक्तेन पात्रेण एव ज्ञायते यत् एतैः तथा दुष्टः पदार्थः कश्चन अभोजि। कथं नाम ते तत्र तस्य पात्रस्य यदा मार्जनं क्रियते तदा मार्जनात् परं तत्र विद्यमानः दुर्गन्धः न गच्छत्येव, न शुध्यति एव तत्। अग्रे कथयति, यैस्तु भुक्तं पात्रं संस्कारेण शुध्यति, यैः सम्यक् भोजनं क्रियते, आचारयुक्तं भोजनं क्रियते यस्मिन् पात्रे, तेषां तत्पात्रस्य प्रक्षालनानन्तरं ततः यः कोऽपि दुर्गन्धः न आगच्छति। यतः ये शाकाहारं कुर्वन्ति, उत्तमं समीचीनम् आहारं कुर्वन्ति, तेषां पात्रात् तथा दुर्गन्धः आगन्तुं न शक्नोति। अतः यैस्तु भुक्तं पात्रं संस्कारेण शुध्यति, संस्कारेण तद् क्षारोदक प्रक्षालनादिना संस्कारेण शुध्यति, ते अनिरवसिताः। ते न निरवसिताः, ते अनिरवसिताः, ते न निष्कास्यन्ते स्म पूर्वम्। अधुना अद्यतनकाले तु एषः विषयः नान्तर्भवति, यस्य यथा बुद्धिः भवति सः तथा यत्किमपि खादति। किम् अधिकं वदामः,
तत्र मानवगर्भम् अपि केचन मानवाः एव खादन्तः सन्ति अद्यत्वे लोके, तथा अनाचारः सर्वत्र वर्तते। परन्तु पूर्वं कश्चन नियमः भवति स्म, यः दुष्टं पदार्थं खादति सः निष्कास्यते स्म, चाण्डालादिः नगरादेव बहिष्क्रियते स्म, गच्छ। एवमेव येषां तु तत्पात्रेण तादृशः दुर्गन्धः न आयाति, परिष्कारः संस्कारः भवति पात्रस्य, ते अनिर्वसिताः, ते न निष्कास्यन्ते स्म इति कश्चन प्रकारः स्यात्। पूर्वं परिशीलनाय, नाम के धूर्ताः अनिष्टं खादन्तः सन्ति, केषां पात्रेभ्यः दुर्गन्धः आगच्छति, केषां पात्रेभ्यः दुर्गन्धो नायाति। अतः तेषां पात्रघ्राणद्वारा इदं ज्ञायते स्म यत् एतैः अनिष्टं धर्मविरुद्धं किमभुक्तम् अस्ति पात्रे, अतः पात्राणां मार्जनम् एव न जायमानं वर्तते, पात्राणां संस्कारः एव न जायमानः वर्तते इति कृत्वा ते निष्कास्यन्ते स्म। येषां तु तथा न भवति स्म, ते न निष्कास्यन्ते स्म, ते न बहिष्क्रियन्ते स्म, अतः ते अनिर्वसिताः भवन्ति स्म इति भाष्ये स्पष्टम् इति कथयति। तर्हि सूत्रार्थः कः कृतः? अबहिष्कृतानामिति। पूर्वं यदुक्तं व्याख्यात्र तन्मूले द्रष्टव्यम्। अबहिष्कृतानां शूद्राणां प्राग्वत्, नाम अबहिष्कृताः सन्ति ये शूद्राः, तद्वाचकाः सन्ति ये शब्दाः, तेषां शब्दानां समाहारद्वन्द्वे एकवत्वं भवति। एवं खलु? अग्रे किं कथयति? तत्र उदाहरणं दास्यते, अग्रे दास्यते। अबहिष्कृतानां शूद्राणाम् इति, शूद्राणाम् इति नाम सूत्रार्थवेलायां शूद्राणाम् इति उक्तम्, अथवा सूत्रे यत्पदं शूद्राणाम् इति उक्तं तस्य अर्थं करोति। किं कथयति? त्रैवर्णिकेतरः शूद्रशब्देन विवक्षितः इति। त्रैवर्णिकेतरः ब्राह्मणः, क्षत्रियः, वैश्यः इति त्रिषु वर्णेषु यः नान्तर्भवति सः शूद्रशब्देन विवक्षितः। अग्रे कथयति अनिर्वसितानाम् इति लिङ्गात् इति। अनिर्वसितानां नाम यः न निष्कासितः, यस्य यद् विशेषणम् उपरि प्रदत्तं वर्तते अनिर्वसितानाम् इति, तत्र अनिष्कासित नाम अनिष्कासिताः ये भवन्ति अथवा निष्कासिताः ये क्रियन्ते, सः विषयः शूद्राणां विषये प्रवर्तते। अपि च ते शूद्राः वर्णत्रयात् भिन्नाः, भिन्नेषु अन्तर्भवन्ति इति। वर्णव्यवस्था च कर्मानुसारं भवति इत्यपि वयं जानीमः। आनुवांशिकी वर्णव्यवस्था वेदविरुद्धा। यद्यपि अद्यत्वे आनुवांशिकी वर्णव्यवस्था एव परिपाल्यमाना वर्तते, परन्तु पूर्वं तथा न भवति स्म। अद्य अपि क्वचित् जनाः आनुवांशिकवर्णव्यवस्थां न पालयन्ति, गुणानुसारं कर्मानुसारमेव वर्णव्यवस्थां परिपालयन्ति। अत एव चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः इति गीतायां श्रीकृष्णः वेदतत्त्वं कथयति। अतः तादृशाः शूद्राः ये वर्णत्रयेनान्तर्भवन्ति स्म, तेषाम् एव निष्कासनम् अथवा बहिष्करणम् अथवा अबहिष्करणम् इत्यादि विचारः क्रियते स्म प्राक्। यतः ततः ये वर्णत्रये ये भवन्ति स्म तेषां तु उत्तमत्वं भवति स्म। ब्राह्मणः स एव यः उत्तमरीत्या श्रमेण तपसा विद्यायाः ग्रहणं च कुर्यात्। एवमेव क्षत्रियः स एव यः देशरक्षणं कुर्यात्, वैश्यः स एव यः देशस्य समृद्धिं कुर्यात् व्यापारादिना धनादिना। एतत्त्रयं यः न कर्तुं शक्नोति स्म सः शूद्रः भवति स्म। शूद्रेषु अपि ये चाण्डालादयः अतीव दुष्टकर्माणि कुर्वन्ति स्म तेषां निष्कासनं बहिष्करणं भवति स्म। ये न कुर्वन्ति स्म तेषां तु बहिष्करणं न भवति स्म। अपि च ब्राह्मणादौ विद्यमानः तादृशं कर्म यदि करोति स्म तर्हि सः शूद्रत्वमेव प्राप्नोति स्म। अतः तादृशस्य शूद्रस्य तत्र निष्कासनं भवति स्म। अपि च अत्र अवधारणम् इदं कर्तव्यम्,
शूद्रः नाम त्रयः वर्णाः ये वर्तन्ते ततः इतरः इत्युक्तम्। नाम तत् गुणत्रयमपि यस्मिन् नास्ति, ब्राह्मणत्वं नास्ति, क्षत्रियत्वं नास्ति, वैश्यत्वं नास्ति, अतः सः शूद्रकोटौ अन्तर्भवति स्म। ते निकृष्टाः इति भावः नास्ति अत्र, इति बुद्धिः कर्तव्या। परन्तु तेषु अपि ये चाण्डालादयः अतीव दुष्टकर्मरताः वर्तन्ते ते एव बहिष्क्रियन्ते स्म। अन्यथा उत्तमाः ये सन्ति ब्राह्मणादिवर्णत्रयस्य तत्र नाम सेवायै ये सर्वदा तत्पराः भवन्ति, सेवा अपि तत्र कुतः उच्यते चेत् नाम तेषां तत्र सामर्थ्यमेव न भवति स्म। यत् अस्माभिः विद्याध्ययनं कर्तव्यम् अथवा अस्माभिः बाहुबलं प्रकटय्य देशरक्षा कर्तव्या अथवा अस्माभिः तत्र व्यापारादिना देशस्य समृद्धिः कर्तव्या, तदा तादृशेभ्यः व्यवस्था दीयते स्म। अस्तु भोः, त्वया अन्यत् किमपि न कर्तुं शक्यते तर्हि एतेषां सेवां करोतु, एतेषां वस्त्राणि प्रक्षालयतु, एतेषां शौचालयान् प्रक्षालयतु, अथवा एतेषां क्षेत्रे कार्यं करोतु, एतेन भवानपि जीविकां प्राप्स्यति, भवानपि सुखी जीवनं तत्र व्यतीतं करिष्यति। आम्, यदि भवतः सामर्थ्यम् आगच्छति आगच्छतु, प्रविशतु ब्राह्मणकोटौ, आगच्छतु प्रविशतु वैश्यकोटौ, आगच्छतु प्रविशतु तत्र क्षत्रियकोटौ, एवं कर्मानुसारं तत्र व्यवस्था भवति स्म। अस्तु, सः एकः विषयः विस्तरेण भिन्नतां कदाचित् भजेत, अतः वयं प्रकृते कः प्रसङ्गः प्रचलति तत्रैव आगच्छामः। अपेक्षितः विचारः तु निश्चयेन अत्रापि कर्तव्यः एव भवतु। कथयति प्राग्वदिति, मूले उक्तं प्राग्वदिति, तस्य अर्थं कथयति समाहारद्वन्द्वः एकवदित्यर्थः। नाम समाहारद्वन्द्वः भवति, तत्र एकवद्भावश्च भवति इत्यर्थः। समीचीनम्। उदाह्रियते किम्? तक्षायस्कारम्। प्राचीन वाङ्मयेऽपि इदमेव उदाहरणं वर्तते, भाष्ये अपि स्यादेव, अतः सर्वैः एकमतद्वारा इदम् उदाहरणं स्वीकृतम्। अस्तु, कथं विग्रहः? तक्षाणश्च अयस्काराश्च। तत्र तक्षन् इति शब्दः नान्तः शर्मन् इति शब्दवत् पुल्लिङ्गे भवति। तक्षा तक्षाणौ तक्षाणः, शर्मा शर्माणौ शर्माणः इत्यादिवत्। अतः बहुवचने तक्षाणः इति भवति। अलौकिकविग्रहः कथं? तक्षन् जस् अयस्कार जस्, चार्थे द्वन्द्वः इति समासः, प्रातिपदिकसंज्ञा सुबलुक् तक्षन् अयस्कार, न लोपः प्रातिपदिकान्तस्य इत्यनेन तक्षन् इत्यस्य नकारस्य लोपः, तक्ष अयस्कार, न लोपः सुपसर्गसंज्ञातुक् विधिषु इत्यनेन तत्र इति नियमसूत्रद्वारा दीर्घः भवति। तक्षाकार सवर्णदीर्घः भवति, अकः सवर्णे दीर्घः इत्यनेन, अतः तक्षायस्कार इति भवति। समीचीनम्। इति विग्रहः इति एतावत् उक्तवान् व्याख्याता। ततः परम् अस्माभिः तत्र तक्षायस्कार इत्यस्य तत्र समाहारद्वन्द्वे एकवद्भावः शूद्राणाम् अनिर्वसितानाम् इत्यनेन, अपि च सु अम् पूर्वरूपं तक्षायस्कारम् इति प्रयोगः भवति। कथयति अनिर्वसितानाम् इत्यस्य प्रयोजनमाह। नाम सूत्रे अनिर्वसितानाम् इति किमर्थम् उक्तम्? किं प्रयोजनमाह? कथयति पात्रादिति चाण्डालमृतपाः इति उपरि उक्तम्। पात्रात् बहिष्कृतानां तु चाण्डालं मृतपाः इत्येव भवति। चाण्डालाश्च मृतपाश्च, चाण्डालमृतपाः इति एव तत्र इत्येव तत्र प्रयोगः व्यवह्रियते इत्यर्थः। तत्र चाण्डालः इत्यपि काचित् शूद्रकोटिः, शूद्रादपि अधः विद्यमाना कोटि इत्येव वक्तव्यम्। अपि च मृतपाः इत्यपि काचित् शूद्रकोटिः एव वर्तते। मृतपः इति चाण्डालस्तु ज्ञायते, मृतपः इत्यस्य तदेव शूद्रकोटिविशेषः एव अस्ति।
अस्माकं भाषायां तत्र तेषां नामविशेषः उच्यते डुमण इति। अतः तस्य अर्थगतः तु व्युत्पत्तिगतः अर्थः तु चिन्तयितुं शक्यते। तत्र मृत् शब्दः, मृत् इति शब्दस्य तु तत्र यः मरणं प्राप्नोति सः मृत् इति भवति खलु। पाः मृतेन पाति अथवा किमपि तादृशी व्युत्पत्तिः तत्र आश्रयणीया अथवा रूढः अपि अयं शब्दः भवितुम् अर्हति। तद् शूद्रकोटौ एव इदमपि अन्तर्भवति, चाण्डाल मृतपश्च। परन्तु एते पात्रात् बहिष्कृताः भवन्ति। एते चाण्डालत्वम् अथवा मृतपत्वं कदा प्राप्नोति, कथं प्राप्नुवन्ति इति चेत् एते तथा दौष्टिं कुर्वन्ति, एतेषां पात्राणां परिष्कारः न जायते। अतः पात्रात् बहिष्कृतानां कोऽर्थः कथयति अग्रे। एतद्भुक्तस्य संस्कारेणापि नास्ति शुद्धिरिति। एतद्भुक्तपात्रस्य व्याख्याता कथयति एतद्भुक्तपात्रस्य नाम एतयोः भुक्तस्य पात्रस्य, एताभ्यां भुक्तस्य पात्रस्य, काभ्यां चाण्डाल मृतपाभ्याम् अथवा एतैः चाण्डाल मृतपैः भुक्तस्य पात्रस्य संस्कारेणापि नास्ति शुद्धिरिति। अतएव भाष्याद् विज्ञेयम्। भाष्ये तथा नियमः कृतः वर्तते। भाष्ये अपि अग्रे कथयति धर्मशास्त्रेषु च प्रसिद्धमेतत्। धर्मशास्त्रेषु एषा प्रसिद्धिः वर्तते। अतः धर्मशास्त्रात् प्रसिद्धिम् आदाय तद् इदम् उच्यते। समीचीनम्। अतः सम्यगेव अस्ति। अत्र यः कोऽपि तत्र असङ्गतः विचारः यः कोऽपि नास्ति एव। यः दौष्ट्यमाचरति तस्य निश्चयेन बहिष्करणं स्यादेव। परन्तु अद्यत्वे कालः प्रवृत्तः लोकतन्त्रप्राधान्यम् इति कृत्वा यस्य मनसि यथा आगच्छति सः तथा वेदविरुद्धाचारं कृत्वा सर्वं प्रकृतिमपि नाशयन् वर्तते। आत्मनः तु नाशं कुर्वन्नेव अस्ति। परन्तु मध्ये काचित् एषा व्यवस्था विकृतं रूपं स्वीकृतवती। शूद्रः अस्पृश्यः समीपं न आगच्छेत् इति अबहिष्कृतानां शूद्राणाम् अपि सा एव गतिः आरब्धा कैश्चित् धूर्तैः, तथा कथित ब्राह्मणादिभिः। अस्मद् उपयोगाय ये सन्ति शूद्राः उत्तमाः सन्ति, स्वच्छाः वर्तन्ते, अमलिनाः वर्तन्ते, तेषामपि एवमेव ताडनं, भर्सनं, तर्जनं, बहिष्करणवत् व्यवहारः आरब्धः। तस्य दुष्प्रभावः जातः। ते अस्माकं विरोधे अद्यत्वे सन्ति। यवनत्वेन परिवर्तिताः सन्ति, क्रैस्तवत्वेन परिवर्तिताः सन्ति, केचन भिन्नभिन्नसम्प्रदायेषु विभक्ताः सन्ति, वैदिकधर्मस्यैव शत्रवः सम्पन्नाः सन्ति। अतः तादृशी दृष्टिः अस्माभिः शास्त्रात् न कर्तव्या। शास्त्रस्य विरुद्धार्थं विधाय तादृशी दृष्टिः नास्माभिः स्थापनीया भवतु इति एतावान् विषयः एतत् सूत्रगतः वर्तते शूद्राणाम् अनिर्वसितानाम् इति। इदानीं वयम् अग्रिमं सूत्रं द्रक्ष्यामः। अग्रिमं सूत्रं भवति तत्र पठामि गवाश्वप्रभृतीनि च इति। गवाश्वप्रभृतीनि सूत्रस्य पदच्छेदः द्रष्टव्यः। गवाश्वप्रभृतीनि इति प्रथमाविभक्तेः बहुवचनं वर्तते। च इति अव्ययं वर्तते। तत्र अस्य विग्रहः इत्थमुच्यते गवाश्वं प्रभृति येषां तानि गवाश्वप्रभृतीनि। नाम गवाश्व इति शब्दः प्रभृति नाम तत्र आरम्भवाचकः अथवा आदिवाचकः। गवाश्व इति आदिशब्दः वर्तते अथवा प्रभृति अस्ति येषां, ते शब्दाः गवाश्वप्रभृतिशब्दाः भवन्ति। गणपाठः अत्र वर्तते। गवाश्वादयः केचन शब्दाः गणपाठे पठिताः वर्तन्ते आचार्येण। ते शब्दाः अस्माभिः अत्र
पठ्यन्ते, तेषां सकृतपाठः करिष्यते अस्माकं नियमानुसारम्। शब्दपरिचयोऽपि भवति। अस्तु, तत्र द्वन्द्वः इति अनुवर्तते। द्वन्द्वश्च प्राणिदूर्यसेनाङ्गानाम् इत्यतः द्विगुरेकवचनम् इत्यनुवर्तते इति वयं जानीमः एव। पश्यामः, एकवारं गणपाठं कुर्मः। तत्र गणपाठः एवं भवति। गवाश्वम्, गवाविकम्, गवैडकम्, अजाविकम्, अजैडकम्, कुब्जवामनम्, कुब्जकिरातम्, पुत्रपौत्रम्, श्वचण्डालम्, स्त्रीकुमारम्, दासीमाणवकम्, शाटीपटीरम्, शाटीप्रच्छदम्, शाटीपट्टिकम्, उष्ट्रखरम्, उष्ट्रशशम्, मूत्रशकृत्, मूत्रपुरीशम्, यकृन्मेदः, मांसशोणितम्, दर्भशरम्, दर्भपूतीकम्, अर्जुनशिरीषम्, अर्जुनपुरुषम्, तृणोपलम्, तृणोलपम्, शब्दद्वयमपि अस्ति। तृणोपलम् इत्यपि अस्ति, तृणोलपम् इत्यपि अस्ति। दासीदासम्, कुटाकुटम्, भागवती भागवतम् इति गवाश्वप्रभृतीनि। एते शब्दाः गवाश्वप्रभृतीनि गणे पठिताः वर्तन्ते। भवतु, प्रकृतमनुसरामः, व्याख्यां पश्यामः। किं कथयति? गवाश्वप्रभृतीनि च यथा गणे पठितानि। एवं खलु? गवाश्वप्रभृतीनि सूत्राणि शब्दानि गणे यथा पठितानि तथैव साधूनि इत्यर्थः। यथा तेषां पाठः कृतः वर्तते तथैव तेषां साधुत्वम् अङ्गीकर्तव्यम्, तावदेव। गवाश्वमिति तत्र सूत्रार्थः मूले कः कृतः, अयमेव भावः तस्य, यः व्याख्यात्रा उक्तः अथवा सूत्रार्थस्य भावः व्याख्यात्रा उक्तः इति वक्तव्यम्। किमुक्तम्? किं मूले उक्तम्? यथोच्चारितानि साधूनि स्युः शेषपूर्णेन सूत्रं व्याख्यातं वर्तते। गवाश्वप्रभृतीनि च यथोच्चारितानि साधुनि स्युः, नाम यथा उच्चारितानि वर्तन्ते गणे तथा तेषां साधुत्वम् अवगन्तव्यम्। किमर्थं निपातनस्य अपेक्षा एषा जाता? नाम गणपाठं विधाय तत्र एतेषां सूत्राणां निपातनम् अथवा पाठः यः कृतः तस्य पाठस्य अपेक्षा का जाता इति चेत् तत्तु वयं कानिचन उदाहरणानि पुरस्कृत्य अत्र द्रक्ष्यामः। समीचीनम्। प्रथमम् उदाहरणं किमुदाहृतं? गवाश्वम् इति। तद्विषये चर्चां कुर्मः। किं कथयति? गावश्च अश्वाश्च लौकिकविग्रहः। अलौकिकविग्रहः गो, जस्, अश्व, जस्, प्रातिपदिकसंज्ञा सुबलुक्। गो अश्व समासः अपि वक्तव्यः प्रातिपदिकसंज्ञातः पूर्वं चार्थे द्वन्द्वः इत्यनेन। सा प्रक्रिया सर्वत्र सामान्या, भवन्तः जानन्ति इति कृत्वा विशेषेण न उच्यते मया, यदा कदा उच्यते। तर्हि गो, जस्, अश्व, जस् सुब्लुक्, गो अश्व इत्यवस्थायां तत्र अवङादेशः भवति। केन भवति चेत् अवङ्स्फोटायनस्य इति खलु। गोशब्दस्य अवङादेशे सति गव अश्वम् सवर्णदीर्घः गवाश्वम्, गव अश्व, गवाश्व एतेन सूत्रेण तदेव यथा पठितानि तद् पठन नाम सूत्रे पाठसामर्थ्यादेव तत्र साधुत्वं नाम समाहारः अत्र वर्तते। समाहारे च
एकवद्भावपूर्वकम् अयं शब्दः गणे पठितः वर्तते अथवा इदं पदं गणे पठितं वर्तते इति कृत्वा अस्य तथैव स्वीकारः। अत्र सर्वाणि अपि पदानि एव पठितानि सन्ति गणे इति अवधानं कर्तव्यम्। यः कोऽपि शब्दः न पठितः, प्रातिपदिकत्वेन न पठितः वर्तते, सर्वाणि अपि तत्र पदानि एव पठितानि वर्तन्ते। भवतु। ततः अग्रे कथयति व्याख्याता, अत्र विभाषा वृक्षा इति, विभाषा वृक्ष इति वक्तव्यम्। तत्र विभाषा वृक्ष मृगतृणधान्य अग्रिममेव सूत्रं यदस्माभिः आरप्स्यते इति पशुद्वन्द्वात् विकल्पे प्राप्ते नित्योऽयं विधिः। तत्र पश्यन्तु विभाषा मृगतृणधान्य व्यञ्जन पशु, पशुशब्दोऽपि गृहीतः। गवाश्वम् इत्यत्र गौः पशुः कश्चन वर्तते, अश्व इति कश्चन पशुः इति वर्तते। अतः प्रकृते तेन विकल्पः प्राप्यमाणः वर्तते, कस्य? समाहारद्वन्द्वत्वस्य। परन्तु अनयोः समाहारद्वन्द्वः नापेक्षितः, एवं किल? अनयोः नित्यतया समाहारः एव अपेक्षितः इति कृत्वा तेन विकल्पे प्राप्ते नित्यार्थम् अयं विधिः, अथवा नित्यार्थं तत्र इदं पदं गवाश्वादि गणे पठितम्, एवं खलु? अग्रे कथयति, अत्र नाम अस्मिन् उदाहरणे गवाश्वम् इत्यत्र सर्वत्र विभाषा गोः इति प्रकृतिभावे पूर्वरूपे च गो अश्वम् गोश्वम् इति नैकत्वम् इति न एकत्वनियमः। समीचीनम्। सर्वत्र विभाषा गोः इति सन्धि प्रकरणे प्रकृतिभाव प्रकरणे पठितं सूत्रं स्मरेयुः भवन्तः इति अहं विश्वसिमि। विकल्पेन तेन प्रकृतिभावः क्रियते स्म। गो अग्रम, गोग्रम, तत्र प्रकृतिभावः यत्र भवति स्म तत्र गो अग्रम इत्यपि प्रयोगः भवति स्म। यस्मिन् पक्षे प्रकृतिभावः न भवति स्म तत्र पूर्वरूपं भवति स्म गोग्रम इति वदामः स्म। पुनः अग्रे गत्वा तत्र अन्यः अपि विधिः आरभ्यते स्म अवङ्स्फोटायनस्य। तं विधिमपि मेलयित्वा तत्र वयं गवाग्रम् इति त्रिविधं रूपं निर्मामः स्म। तर्हि अत्रापि तादृशी एव स्थितिः अस्ति खलु। गो इति शब्दात् परे अकारादिः शब्दः अस्ति एव, अश्व इति। तथा चेत् सर्वत्र विभाषा गोः इति नियमात् प्रकृते अपि पूर्वरूपं स्यात् अत्र समाहारे। तथा चेत् गो अश्वम् इति प्रकृतिभावयुक्तम् एकं रूपं लभ्येत यन्नापेक्षितम्, अपि च पूर्वरूपयुक्तम् अपि रूपम् एकं लभ्येत। कः? किं? गोश्वम् इति यदपि च नापेक्षितम्। अतः कथयति इति न एकत्वनियमः, नाम अस्मिन् एकत्वे एतादृशः नियमः न। कथयति यथोच्चारितानि इत्युक्तेः, नाम गवाश्वादीनि गवाश्वप्रभृतीनि च, नाम गणपाठे उच्चारणसामर्थ्यात् गणपाठे पाठसामर्थ्यात् इत्युक्तेः गणे गवाश्वम् इत्येव निर्देशात्। गणे तत्र गवाश्वम् इत्येव तत्र पठितम्, अतः इति निर्देशात् अस्मिन् एकत्वविधौ एतादृश प्रकृतिभावः अपि च एतादृशः विकल्पेन तत्र पक्षे पूर्वरूपादिकम् अत्र न भवति इत्यर्थः खलु। कथयति गवाश्वादिषु यथोच्चारितं द्वन्द्ववृत्तम् इति वार्तिकमत्र मानम्। समीचीनम्। यथोच्चारितं द्वन्द्ववृत्तम् इति वार्तिकं भाष्ये पठ्यते, अस्मिन् सूत्रे एव पठ्यते। अत्र यद्वन्द्ववृत्तं वर्तते, यथा द्वन्द्वत्वेन एते शब्दाः पठिताः वर्तन्ते, यथा उच्चारिताः वर्तन्ते तथैव एते स्वीकर्तव्याः।
अन्ये केऽपि विधय अत्र यदि प्राप्यमाणाः वर्तन्ते सर्वत्र विभाषागोः इत्यादयः तेषाम् अत्र प्रवृत्तिः न भवति। गवाश्वम् इत्येव तावदेव तत्र सन्तु नाम अन्ये अपि विधयः विहिताः गोशब्दविषये अतिपरतः। अतः ते ये केऽपि विधयः अत्र न प्रवर्तन्ते। अतः भाष्यस्थवार्तिकेन अपि तत्र नियमं क्रियते। अतः अयं तद्वार्तिकम् आदाय अतः एतादृशः सूत्रार्थः तत्र क्रियते। कः? यथोच्चारितानि साधूनि स्युः इति। नाम भाष्यवार्तिकं यथोच्चारितं द्वन्द्ववृत्तम् इति कृत्वा इति भाष्यवार्तिकं पुरस्कृत्य तादृशम् अर्थं कृतवान् ग्रन्थकारः सूत्रस्य इत्यर्थः। तदत्र मानं भवति, तदपि अत्र लिङ्गं भवति एतादृशव्यवस्था कथने इति कथयति कः? व्याख्याता। समीचीनम्। अग्रिमम् उदाहरणं वर्तते दासीदासम् इति। कथमत्र विग्रहः इति चेत् दास्यश्च दासाश्च एवं खलु। अस्य अपि तत्र गणे पाठस्य का आवश्यकता पतिता चेत् तत्रापि अस्ति विचारः। दास्यश्च दासाश्च इति लौकिकविग्रहः क्रियते। दासी जस् दास जस् इति अलौकिकविग्रहः क्रियते। समीचीनम्। तत्र कथयति अग्रे व्याख्याता अत्र एकत्वनियमः। अत्र एकत्वनियमः क्रियते गणे पाठसामर्थ्यात्। समाहारे एकत्वम् एकवद्भावः क्रियते। एकवद्भावाय तत्र गणे पाठः क्रियते। कथयति पुमान् स्त्रिया इति एकशेषस्तु न इति एकशेषस्तु निपातनात् न। अत्र यः एकत्वनियमः यः विहितः वर्तते विशेषेण तत्र समाहारे अयं शब्दः यः निपातितः वर्तते दासीदासम् तत्र पुमान् स्त्रिया इति एकशेषः अस्माभिः अग्रे पठिष्यते। नाम स्त्रिया पुमान् अवशिष्यते इति। अतः एव पिता च माता च पितरौ, बालकश्च बालिका च बालकौ, एवं पुत्रश्च पुत्री च अथवा पुत्री च पुत्रश्च पुत्रौ। कुतः? तत्र एकः भवति पुमान् अर्थात् पुल्लिङ्गे भवति, अपरा भवति स्त्री अर्थात् स्त्रीलिङ्गे भवति। तयोः उभयोः समान रूपयोः यः पुमान् वर्तते पुल्लिङ्गः यः वर्तते स एव तत्र अवशिष्यते इति एकशेषः भवति। तथा चेत् पुत्रश्च पुत्री च इतिवत् तत्र दासाश्च दास्यश्च इत्यत्रापि पुंसः एव तत्र एकशेषः भवितुमर्हति खलु। तथा चेत् दासीदासम् इति प्रयोगः एव न भवेत्, दासाः इत्येव वक्तव्यम् अथवा दासौ इति वक्तव्यम्। परन्तु तथा न, प्रकृते एकशेषः नापेक्षितः। पुमान् स्त्रिया इत्यनेन सूत्रेण एकशेषः नापेक्षितः। अतः अत्र निपातनवशात् नाम गणे एतत् शब्दस्य निपातनवशात् तत्र एकशेषो न भवति। अतः पृथक् पृथक् दासशब्दः दासीशब्दश्च पृथक् पृथक् श्रूयते। दासीदासम् इति। समीचीनम्। इति एतावान् विचारः एतत् सूत्रगतः वर्तते। अग्रे कथयति इत्यादीति। इत्यादि इत्यपि उक्तवान् खलु। तर्हि इत्यादि इत्यनेन अन्येपि शब्दाः ये गणे पठिताः तेऽपि सिद्ध्यन्ति। तेषु अपि एकवद्भावः ज्ञातव्यः इत्यर्थः। कथयति अग्रे गवाविकम् गवैडकम् इत्यादि वृत्तौ स्पष्टम्। नाम वृत्तौ इत्यादि गणपाठः पठितः। सः गणपाठः तस्मिन् गणपाठे अन्ये ये शब्दाः वर्तन्ते ते शब्दाः अपि
प्रकृते अस्माभिः ज्ञातव्याः इत्यर्थः। तर्हि इदमस्ति अत्र प्रयोजनम्। एतावांश्च विशेषः अस्ति अस्मिन् सूत्रे। इदानीं वयम् अग्रिमं सूत्रं पठामः, अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति एवं: विभाषा वृक्ष मृगतृणधान्य व्यञ्जन पशुशकुन्यश्व वडव पूर्वापराधरोत्तराणाम् इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। विभाषा इति प्रथमा विभक्तेः एकवचनान्तं भवति। ततः द्वितीयं पदं भवति वृक्ष मृगतृणधान्य व्यञ्जन पशुशकुन्यश्व वडव पूर्वापराधरोत्तराणाम् इति द्वितीयं पदं भवति। द्वितीयं पदं यद् दीर्घं पदं वर्तते तस्य विग्रहम् एकवारं पश्यामः। शब्दपरिचयः भविष्यति, अवान्तरशब्दपरिचयः भविष्यति। तत्र इतरेतर योगः एव वृक्षश्च मृगश्च तृणञ्च धान्यञ्च व्यञ्जनञ्च पशुश्च शकुनिश्च अश्ववडवौ च अथवा अश्ववडवञ्च एकवचने अपि भवितुमर्हति। पूर्वापरञ्च अधरोत्तरञ्च इत्येतेषां द्वन्द्वः विभाषा एकवद्भवति। नाम अत्र ये एते पठिताः तेषां तत्र अधरोत्तरञ्च एतावत्पर्यन्तं विग्रहः कृतः खलु। तथा वृक्ष मृग तृण धान्य व्यञ्जन पशुशकुन्यश्व वडव पूर्वापराधरोत्तरम् पूर्वापराधरोत्तराणि बहुत्वेन तत्र वक्तव्यम्। तेषां वृक्ष मृग तृण धान्य व्यञ्जन पशुशकुन्यश्व वडव पूर्वापराधरोत्तराणाम् एवं रीत्या विग्रहः कर्तव्यः भवतु नाम। इदानीं सूत्रार्थं प्रति आगच्छामः। व्याख्याता किं कथयन्नस्ति तत् पश्यामः। कथयति द्वन्द्व इत्यनुवृत्तम्। द्वन्द्वे तद् अस्माभिः सर्वत्र चर्च्यते एव। द्वन्द्वश्च प्राणितूर्यसेनाङ्गानां ततः कथयति अग्रे एकापि षष्ठी विषयभेदात् भिद्यते इति। सूत्रे षष्ठी एका एव वर्तते। नाम षष्ठ्यन्तं पदम् एकमेव वर्तते। किं? वृक्षमृगतृणधान्य इत्यादि। सा षष्ठी सूत्रगत अथवा पदगत विषय भेदात् भिद्यते। तस्याः सर्वस्याः विषष्ठ्याः तत्र समानः एव अर्थः अथवा समानमेव अर्थम् आदाय तत्र सदृशी एव व्यवस्था उच्यते इति नास्ति। कथयति कुतः भिद्यते। एतादृशः भेदः अस्माभिः पूर्वमपि बहुत्र सूत्रेषु दृष्टः वर्तते। तादृशं भेदमादाय सूत्रार्थः बहुत्र कृतः वर्तते। कुतः कथयति वृक्षादि सप्तानां वृक्षादयः आदौ ये सप्त शब्दाः पठिताः के वृक्ष मृग तृण धान्य व्यञ्जन पशु शकुनि एते ये सप्त शब्दाः पठिताः सन्ति तेषां वृक्षासप्तानाम् अवयवत्वेन अन्वयः। समीचीनम्। षष्ठ्या अवयवषष्ठी तत्र अवगन्तव्या इत्यर्थः। अवयवत्वेन अन्वयः नाम वृक्षादीनां द्वन्द्वः इति। नाम एते वृक्षादयः शब्दाः यदा द्वन्द्वस्य अवयवभूताः भवन्ति तदा कस्यचित् द्वन्द्वस्य अवयवभूताः भवन्ति तदा तत्र विकल्पेन एकपदभावः वक्तव्यः इति अग्रे वक्ष्यते। सूत्रार्थः करिष्यते। अग्रे तदेव तमेव विषयं स्फुटीकुर्वन् कथयन्नस्ति वृक्षाद्यवयवको द्वन्द्वः इति लभ्यते। एते सप्त ये वृक्षादयः पठिताः सन्ति तेषु यदि एते कस्यचित् द्वन्द्वस्य अवयवभूताः भवन्ति तदा द्वन्द्वः तदा एकपदभावः विकल्पेन भवति इत्यर्थः। समीचीनम्। अग्रे कथयति वयं किं विचारयन्तः स्मः एकापि षष्ठी विषयभेदात् भिद्यते इति। तर्हि प्रकृते
सप्तसु शब्देषु अथवा सप्तशब्दानां सन्दर्भे एषा षष्ठी अवयवत्वेन तिष्ठति इति अवयवार्थत्वेन अत्र षष्ठ्याः प्रयोगः वर्तते इति अग्रे कथयति अश्ववडवौ इत्यादि युगलत्रयस्य तत्र द्वन्द्वयुगलत्रयमपि पठितं वर्तते सूत्रे शकुनीति शब्दः नाम सप्तभ्यः शब्देभ्यः परं युगलत्रयं पठितं किम् अश्ववडव अपि च अश्ववडव पूर्वापर अपि च अधरोत्तर एते पृथक् पृथक् न सन्ति अत्र अश्वशब्दः पृथक् वडवशब्दः पृथक् पूर्वशब्दः पृथक् अपरशब्दः पृथक् अधरशब्दः पृथक् उत्तरशब्दः पृथक् इति न इति द्वन्द्वस्थं युगलत्रयम् अत्र पठितं वर्तते इतः पूर्वं तु सप्तशब्दाः ये पठिताः सन्ति ते तु द्वन्द्वत्वेन युगलत्वेन न पठिताः ते तु पृथक् पृथक् एव पठिताः वर्तन्ते एते इमानि त्रीणि अत्र युगलानि पठितानि वर्तन्ते अतः तत्र कथयति अश्ववडवादियुगलत्रयस्य तु अभेदेन अन्वयः केन नाम द्वन्द्वे इति शब्देन सह द्वन्द्वे एकवद्भावः यः विषयः प्रकृते आरभ्यमाणः वर्तते तेन अत्र अभेदेन अन्वयः वर्तते भेदेन अन्वयः नास्ति कथयति अश्ववडव पूर्वापर अधरोत्र इत्यात्मकः यः द्वन्द्वः द्वन्द्व इत्यनेन सह अभेदः वर्तते कुतः यतः अश्ववडव इति स्वयमेव द्वन्द्वः वर्तते पूर्वापर इति पूर्वमेव द्वन्द्वः वर्तते अधरोत्तर इति स्वयमेव तत्र द्वन्द्वः वर्तते अतः द्वन्द्वेन सह तस्य अभेदः भवति अनुवृत्तितया यः द्वन्द्व इति शब्दः लभ्यमानः वर्तते इति सप्तानां तु तत्र अवयवत्वेन अन्वयः नाम एते यदा द्वन्द्वस्य अथवा द्वन्द्वघटितपदस्य अवयवत्वेन पूर्वपदत्वेन वा उत्तरपदत्वेन वा अवयवत्वेन यदा इमे भवन्ति तदा तत्र एकवद्भावः विकल्पेन भवति इति अर्थः वर्तते इति एकापि षष्ठी अत्र भेदेन नाम विषयभेदात् भिद्यते इति तस्याः पङ्क्तेः व्याख्यातुः तस्याः पङ्क्तेः अयमाशयः इत्यर्थः समीचीनं भवतु तदाह किमाह वृक्षादीनामिति प्राग्वदिति सूत्रार्थः अवलोकनीयः वृक्षादीनां सप्तानां द्वन्द्वः अग्रे अश्ववडवेत्यादि द्वन्द्वत्रयञ्च प्राग्वद्वा प्राग्वद् नाम कथयति अग्रे विकल्पेन एकवदित्यर्थः विकल्पेन एकवद्भावं प्राप्नोति इत्यर्थः समीचीनम् तत्र कश्चन विचारः अत्र इतोपि स्फुटीकर्तव्यः सः विचारः कथम् इति चेत् अग्रे द्रष्टव्यम् वृक्षादाविति मूले किमुक्तम् उपरि पश्यन्तु वृक्षादौ विशेषाणामेव ग्रहणम् इति वार्तिकमस्ति समीचीनम् इन्वर्टेड् कॉमातः आरम्भः कर्तव्यः वार्तिकस्य तत्र मिस्प्रिण्ट् जातमस्ति तत् सम्यक् कुर्मः किमित्युच्यते वृक्षादौ विशेषाणामेव ग्रहणम् इति वार्तिकम् अस्ति वृक्षादौ सप्तमी विभक्तेः एकवचनं भवति वृक्षादयः ये प्रकृते परिगणिताः सन्ति तेषु इत्यर्थः विशेषाणाम् एव ग्रहणम् विशेषाणाम् इति षष्ठ्यन्तम् एव इति अव्ययम् ग्रहणम् इति प्रथमान्तम् कः वार्तिकस्य अर्थः कथयति व्याख्याता किं कथयति वृक्ष विशेषवाचिनां
तृणविशेषवाचिनां वृक्षाद् वृक्ष पश्यन्तु एकवारं व्याख्यातुः पङ्क्तिं पठित्वा आगच्छामः ततः अहं वदिष्यामि। अत्र पङ्क्तौ किञ्चित् इतोपि योजनीयमस्ति। व्याख्यात्र या पङ्क्तिः या वार्तिकस्य यः अर्थः क्रियमाणः वर्तते अत्र किञ्चित् इतोपि योजनीयमस्ति, तद् वदिष्यामि। आदौ अस्य पङ्क्तिं यथावत् पठामः। किं कथयति? वृक्षविशेषवाचिनां तृणविशेषवाचिनां धान्यविशेषवाचिनां पशुविशेषवाचिनां चेत्यर्थः। कः नाम एतेषां विशेषाणाम् एव तत्र ग्रहणं कर्तव्यम् इत्यर्थः। नाम एतेषां यः विशिष्टः अर्थः वर्तते, तस्मिन् अर्थे प्रयुज्यमानः यः शब्दः वर्तते, तत्र तद् वृक्षवाचकस्य शब्दस्य एव अत्र ग्रहणं कर्तव्यम्। एवं खलु? यथा अश्वत्थः वृक्षः, तत्र सामान्यस्य वृक्षशब्दस्य ग्रहणं न कर्तव्यम् प्रकृते, परन्तु वृक्षवाचकः यः शब्दः वर्तते अश्वत्थ इत्यादि शब्दस्य प्रकृते ग्रहणं कर्तव्यम्। अश्वत्थः वृक्षः इत्यत्र वृक्षः विशेषणत्वं प्राप्नोति, अश्वत्थ इति विशेष्यत्वं प्राप्नोति। विशेष्यत्वेन तस्य विशेष्यत्वेन तस्य विशेषत्वं वर्तते। अतः विशेषाणामेव अत्र ग्रहणं कर्तव्यम्। नाम अत्र वृक्ष मृग तृण धान्य व्यंजन पशु शकुनी एतेषां स्वं रूपं न गृहीष्यते। स्वं रूपं शब्दस्य शब्दसंज्ञ इति इत्यनेन एतेषां स्वं रूपं न गृहीष्यते, परन्तु तत्तद्वाचकाः ये शब्दाः वर्तन्ते विशेषाः, न तु विशेषणरूपः, विशेषः यथा अश्वत्थः, शमी, देवदारु इत्यादयः वृक्ष जातिपराः शब्दाः अत्र ग्राह्याः इत्यर्थः। व्याख्याता यां पङ्क्तिमत्र उक्तवान् तत्र किञ्चित् योजनीयम् अस्ति। मध्ये क्रमे किञ्चित् गडबड कृतवान्। तत्र किमुक्तं? वृक्षादौ, तत्र आदिशब्देन वृक्षादयः सप्त अपि गृह्यन्ते। एषः कतीनां परिगणनं कृतवान् पश्यन्तु व्याख्यातारं। वृक्षविशेषवाचिनां तृणविशेषवाचिनां धान्यविशेषवाचिनां पशुविशेषवाचिनां चत्वारः एव परिगणिताः। नाम वृक्ष तृण धान्य पशु एते एव परिगणिताः। मृगः न परिगणितः। उपरि पश्यन्तु मूले मृग इत्यस्ति। पुनश्च व्यञ्जनं न परिगणितं। पुनश्च शकुनि न परिगणितः। एवं खलु? वृक्ष तृण धान्य पशु एतत् चतुर्णामेव परिगणनं कृतवान् अधः। वस्तुतः सप्तपि अत्र परिगणनीयाः। एवं खलु? कुतः? वृक्षादौ, तत्र आदिशब्देन एते चत्वारः एव गृह्यन्ते। वृक्ष, पुनः अपरः मृग इति न गृह्यते, ततः एकं मृग इति त्यक्त्वा तृण इति गृहीष्यते, पुनः धान्य इति गृहीष्यते, धान्यानन्तरं विद्यमानं व्यञ्जनम् इति न गृहीष्यते, पुनः पशु इति गृहीष्यते, पुनः शकुनी न गृहीष्यते। एवं कथम्? एवं न भवति। अतः क्रमेण यदा लिखन्नेव अस्ति भवान्, तर्हि क्रमेण लिखतु, सर्वान् अपि लिखतु, अथवा न लिखतु, आदिशब्देनैव तत्र स्पष्टता भविष्यति। इत्येतत् एकवारमत्र पाठभेदं द्रष्टुम् इच्छामि। कदाचित् पाठान्तरे सर्वेपि परिगणिताः स्युः। एकक्षणम्। सूत्रं विभाषा वृक्षमृगतृण इति खलु? तत्र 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 वृक्षादिनां प्राग्विदिति पठन्नस्मि। वृक्षादाविति वृक्षविशेषवाचिनां तृणविशेषवाचिनां धान्यविशेषवाचिनां। अत्रापि पाठान्तरेपि एषः एव पाठः अस्ति सर्वत्र। पाठान्तरेपि चतुर्णामेव परिगणनं करोति। एतेन भ्रमः जायते पाठकानाम्।
यत् किम् आदिशब्देन एते चत्वारः एव ग्राह्याः वा, यद्यपि समग्रं विषयम् अग्रे पठित्वा स्पष्टता भविष्यति। अपि च आदिशब्दस्य ग्रहणं यदि करोति स्म तदापि वयम् अङ्गीकुर्मः स्म, परन्तु विशेषेण एतेषां चतुर्णाम् एव ग्रहणं कृत्वा चकारमपि योजितवान् अन्ते। किं चेत्यर्थः वृक्षविशेषवाचिनां, तृणविशेषवाचिनां, धान्यविशेषवाचिनां, पशुविशेषवाचिनां च इत्यर्थः। तर्हि मृगः अवशिष्टः, मृग अर्थात् मृगवाचकाः अवशिष्टाः, व्यञ्जनवाचकाः अवशिष्टाः, शकुनिवाचकाः अपि अवशिष्टाः। तेषां ग्रहणं कुतः न क्रियते? तत्र किं स्वारस्यम् चेत् तेषामपि ग्रहणं कर्तव्यम्। आदिशब्देन तेऽपि परिगणनीयाः। वृक्षादौ विशेषाणाम् एव ग्रहणम् इति तत्र वृक्षादिशब्देन एते चत्वारः एव गृह्यन्ते। मध्ये ये त्रयः सन्ति, मृगाः अपि च मृगवाचकाः, व्यञ्जनवाचकाः, शकुनिवाचकाः, एते न गृह्यन्ते इति नास्ति वस्तुतः। कुतः नास्ति? अत्र अहं श्रोतॄणां भवतां स्पष्टतार्थं नागेशपङ्क्तिं प्रमाणत्वेन उपस्थापयन् अस्मि। युक्तिरस्ति, अतः प्रमाणत्वेन स्वीक्रियते। नागेशः अत्र कथयति, एतद् वार्तिकसन्दर्भे भवन्तः अधिकजिज्ञासायै तत्र द्रष्टुं शक्नुवन्ति। सः किं कथयति? आदिना मृगादिषट्कं गृह्यते। आदिना मृगादिषट्कं नाम तत्र वृक्षादौ इत्यत्र आदि इति यः शब्दः पठितः, तेन शब्देन मृगादिषट्कम् अर्थात वृक्ष इति शब्दस्य तु ग्रहणं भवति एव, ततः अग्रे मृगादिषट्कम् अर्थात मृग, तृण, धान्य, व्यञ्जन, पशु, शकुनि एते षट् अपि गृह्यन्ते आदिशब्देन इत्यर्थः। अतः यदि व्याख्याता आरब्धवान् एव अस्ति तर्हि तेन क्रमेण सर्वेषां वक्तव्यं। कथं? वृक्षवाचिनां, मृगवाचिनां, तृणवाचिनां, धान्यवाचिनां, व्यञ्जनवाचिनां, पशुवाचिनां, शकुनिवाचिनां च इत्यर्थः इति वक्तव्यम्। चतुर्णामेव ग्रहणं कृत्वा त्रीणि त्यक्तवान् इत्येतत् सः विषयः भ्रमाय भवति। भवतु, एतादृशभ्रमनिवारणाय एव अस्माभिः प्रयत्नः कर्तव्यः भवति। कदाचित् लेखनसमये बुद्धिगतः प्रमादः अयं भवितुम् अर्हति। सर्वेषां भवति, अस्माकमपि भवति, महताम् अपि जायते। अप्रमादस्तु केवलः ईश्वरः एव। भवतु, कथयति स्वं रूपं शब्दस्या शब्दसंज्ञा इति सूत्रे भाष्यवार्तिकयोः तथोक्तत्वादिति भावः। तत्र भाष्ये पठितवार्तिकयोः अयं विषयः उक्तः इति। तत्र भाष्ये वार्तिकं कथम् अस्ति तद् एकवारम् अहं भवतां पुरतः उपस्थापयितुम् इच्छामि। महाभाष्यम् अस्मिन् सूत्रे PDF संख्या मया पूर्वमेव लिखिता वर्तते, अन्विष्य तत्र वार्तिकमेवमस्ति। सित् तद्विशेषणानां वृक्षाद्यर्थं, तत्र कश्चन प्रसङ्गः अस्ति। स्वं रूपं शब्दस्य शब्दः इत्येव सूत्रे सिन्निर्देशः कर्तव्यः, ततो वक्तव्यं तद्विशेषणानां ग्रहणं भवति इति। किं प्रयोजनं? वृक्षाद्यर्थम् इति तत्र उक्तम्। विभाषा वृक्षमृगतृणधान्य इति प्लक्षण्यग्रोधाः इति एते प्रयोगाः तत्र अवगन्तव्याः। अतः तत्र विद्यमानस्य वार्तिकस्य अत्र अभिप्रायत्वेन इदं वचनम् उक्तवान्। किं? वृक्षादौ विशेषाणामेव ग्रहणम् इति कृत्वा तत्र अयं प्रसङ्गः, तेन प्रसङ्गेन अत्र अयं विषयः स्पष्टः भवति। वृक्षादीनां स्वं रूपं न गृह्यते, अपि तु तेषां विशेषाणामेव अत्र ग्रहणं भवति। नाम तत्र विशेषवृक्षवाचकानां शब्दानाम् एव तत्र ग्रहणं भवति इति। अस्तु, तथा च अग्रे कथयति वृक्षाश्च धवाश्च इत्यादौ नायं विधिरिति फलितम् खलु।
वृक्षाश्च धवाश्च, तत्र वृक्ष इति शब्दः सामान्यतया वृक्षवाचकः, धवाश्च धव इति शब्दः विशेषवाचकः वर्तते। अतः अनयोः मध्ये अयं विधिः न भवति, विकल्पेन एकवद्भाव विधिः न भवति। कथयति किन्तु जातिरप्राणिनामिति नित्यम् एकत्वमेव, नित्यम् एकत्वं जातिरप्राणिनाम् इत्यनेन तत्र नित्यतया एकत्वं भवति इति। अप्राणिनामित्युच्यते नाम वर्जं ये वर्तन्ते शब्दाः, प्राणिवर्जाः ये शब्दाः वर्तन्ते तेषाम्। अत्र वृक्षेषु प्राणाः न भवन्ति इति तु विषयः चर्चनीयः अस्ति, अग्रे चर्चयिष्यामः। यद्यपि सः विषयः अत्रत्यः न, एतस्य अनुगुणं तु तत्र वृक्षेषु प्राणाः न भवन्ति इत्येव उच्यमानं वर्तते। किञ्चित् अहं लाघवेन तत्र वदिष्यामि अग्रिमपाठे। अस्तु, तावत् एतावता अस्माकं विभाषा वृक्षमृगतृणधान्य इति सूत्रस्य वस्तुतः पदच्छेदविचारः पुनश्च सूत्रार्थः अपि दृष्टः अस्माभिः। वार्तिकम् इदानीं पठ्यमानं वर्तते, वार्तिकमपि पठितप्रायमेव, उदाहरणानि द्रष्टव्यानि वर्तन्ते, तद् वयम् अग्रिमपाठे द्रक्ष्यामः। अद्य तावत् एतावदेव पठामः। एतावन्तं विषयं मनसि स्थापयन्तु। अग्रे अत्र सन्ति विचारः किञ्चित् अधिकः एतत् सूत्रगतः, क्रमशः पठन्तः गच्छामः। मङ्गलम्। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।